कृष्ण परब्रह्मणे नमः। श्री सद्गुरु परब्रह्मणे नमः। श्रीमद्भगवद्गीता तृतीयोऽध्यायः। कर्मयोगः। अर्जुन उवाच जायसी कर्मणस्ते मता बुद्धि जनार्दन किं कर्मणि घोरे मां नियोजयसि केशवायामि श्रीदेव वाक्येन बुद्धिं मोहयसीव मे तदेकं वद निश्चित्यायेन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधानि च पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्यं कर्मयोगेन योगिना न कर्मणामनारम्भात् नैकर्यं पुरुषोऽश्नुते। संन्यासनादेव सिद्धिं समधिगच्छति न हि कच्चित् क्षणमपि जातु तिष्ठत्य कर्मकृतो। कार्यते व्यवसाय कर्म सर्वा प्रकृतिर्गुणे कर्मेन्द्रियाणि संयम्यायास्ते मनसा स्मरन्। इंद्रियातान् विमूढात्मा विद्यासारस्य उच्यते यदिन्द्रियाणि मनसा कर्मेन्द्रिय कर्मयोगामसक्तः विशिष्यते एतं कुरु कर्म त्वं कर्मज्ञायो ह्यकर्मणः। यात्रा विचतेन प्रसिद्धेत कर्मणा यज्ञाता कर्मण्योऽन्यत्र लोकोऽयं कर्मबन्धनः। कर्म कौन्तेय मुक्तः सङ्गः समाचर सः यज्ञा प्रजा स्पृशा प्रोवाच प्रजापतिः। देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्त श्रेयपरामवाप्यते। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभावितः। प्रदायैभ्यो ये बुद्धिस्तेन एव च यज्ञशिष्टास्य न सन्तो मुच्यन्ते सर्वकिल्बिषैः। त्वकं भुजन्ते पाप ये त्वत्सत्यात्मकारणात् अन्नाद्भवन्ति भूतानि पर्जन्यादन्न सम्भवः। यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरः समुद्भवम्। तस्मात् सर्वागतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयते हयः। अगोरेन्द्रियारामो मोघं पार्थ स जीवति। यस्मात् स्मरतिरेव स्यात् मानवः। आत्मन्येव स सन्तुष्टः तस्य कार्यं न विद्यते। नैव तस्य पतेनादो नाकृतेनेन कश्चन। सर्वभूतेषु कच्चिदद्धाव्यपाश्रयः। तस्मादसक्तः सततं कार्यं कर्म समाचर। आसक्तो यचरन् कर्म परमाप्नोति पुरुषः। कर्मणैव संसेते मास्तिता जनकादयः। कर्मण्येव संग्राहमेवापि संस्यवसन् कर्तुमर्हसि। यज्ञाचरते श्रेष्ठः सतदेवेतर्वजनः। प्रमाणं कुरुते लोकस्तादनुवर्तते। न मे पादास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। नानवाप्तामात्तव्यं वर्त एव च कर्मणि। यदेह्यहं न वर्तेयं जातो कर्मण्यतन्द्रितः। मामावर्तानुवर्तन्ते मनुष्या पार्थ सर्वशः। उत्थिते योनिमे लोका न तुर्यं कर्म चेदः। संकारस्य कर्तव्यस्य ममाहान्यामिमां प्रजा। भक्ताः कर्मण्य विद्वांसो यदा कुर्वन्ति भारत। जिन्दा सदा शक्ता श्रीकृष्णलोकसङ्ग्रमः। न बुद्धिभेदं जनयेत् ज्ञानं कर्म संगिनाम्। जोषे सर्वकर्माणि विद्यायुक्ता समाचर। प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः। अहङ्कार विमूढात्मा कर्ताहमिति मन्यते। तत्त्वविद्दो महाबाहो गुणकर्मा विभागयोः। गुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृते गुणसम्मूढा सज्जन्ते गुणकर्मसु। कृष्णाविदो मन्दान कृष्णाविचारयेत्। तानि सर्वाणि कर्माणि सन्न्यस्यादात्मचेतसा। निराशीर्नर्मो भूत्वा यज्ञस्वामिगतज्वरः। येमे पदमिदं नित्यमानुतिष्ठन्ति मानवः। श्रद्धावन्तो न श्रूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये त्वया सूयन्तो नानुतिष्ठन्ति मे मतः। सर्वज्ञानानि मूढास्तं विधिनष्टान चेतसः। सदृशं चेष्टते स्वासा प्रकृते ज्ञानवानपि। प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति। इन्द्रियासेन्द्रियास्वादे रागद्वेषौ व्यवस्थितौ। समागच्छेत् यस्या परिपन्दिः। श्रेयान् स्वधर्मविगुणः परधर्मात् धर्मे निधनं श्रेयः परधर्मो भयावहः। अर्जुन उवाच केन प्रयुक्तोऽयं पापं चरति पुरुषः। अनिच्छन्नपि वाचेय बलादेव नियोजितः। भगवानुवाच काम एषा क्रोध एषा रजोगुणः समुद्भवः। नाशनो महापाप्मा विद्येनामिह वैरिणो। धूमेन म्रियते वर्णे यथादर्शो मलेन च। विदर्भेनामृतो गर्भस्तदा तेनेदमामृतम्। आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा। नामरूपेण कौन्तेय दुष्परिणेन इन्द्रियाणि मनोबुद्धिरस्वाधिष्ठानमुच्यते। एतद्विणो हेत्येष ज्ञानमावृत्य देहिनः।
तस्मास्यामिन्द्रियाण्यादौ नियम्य भरतर्षभ आप्नानं प्रजह्येन ज्ञान विज्ञान नाशनम् इन्द्रियाणि परन्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तु एवं बुद्धे परं बुद्ध्वा संशव्यात्मानमात्मना यही क्षेत्रं महाबाहो कामरूपादरासदम् ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः एतत् परं श्री सद्गुरु परब्रह्मार्पणमस्तु एतत् परं श्री जगद्गुरु श्रीकृष्ण